हरे ओम नमः सूर्याय। इदानीं स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां स्वागतम् अत्र विधीयते। अयि भो मित्राणि, भवन्तः सर्वेपि जानन्ति यत् ज्योतिषगणितस्य पाठ्यक्रमेऽस्मिन् तृतीयं पत्रं वर्तते सिद्धान्तशिरोमणेः तावत् त्रिप्रश्नाधिकारान्तो भागः। अद्य यः पठनीयः पाठः वर्तते स वर्तते सप्तदशः। तस्य शीर्षकः वर्तते करणसाधनम्। करणसाधनम् अर्थात् शीघ्रकरणस्य संसाधनम् अत्र अभीष्टम् अस्ति। अतः मया भवतां समक्षं तावत् करणस्य संसाधने के अवयवाः सन्ति, कथं च करणस्य संसाधनम् अस्माभिः कर्तव्यम् इति विषयम् अवलम्ब्य किञ्चित् स्फुटीकरणं वक्तव्यं वा मया उपस्थाप्यते। अयि भो मित्राणि, प्रत्येकस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति। उद्देश्यम् अधिकृत्य यदि विचार्यते चेत् पाठस्यास्य तावत् निम्नलिखितानि उद्देश्यानि सन्ति। पश्यन्तु, भवतां समक्षं तावत् दृश्यन्ते किमिति। भुजकोट्यादीनां साधने तेषां स्वरूप विवेचने च दक्षः भविष्यति। एवमेव कथं तर्हि भुजकोटि साधनं विनैव करणस्य संसाधनम् अस्माभिः न कर्तुं शक्यते। यथा त्रैकोणमिति गणितेषु तावत् एतस्य प्रयोगः तावत् सर्वदा अस्माभिः क्रियते। एवं च शीघ्रकरणस्य साधनपुरस्सरं तस्योपपत्ति प्रतिपादने कुशलः भविष्यति। अर्थात् शीघ्रकरणस्य साधनं कथं कर्तुं शक्यते, तस्योपपत्तौ किं वैशिष्ट्यं तत्र प्रतिपादितं च वर्तते। एतादृशाः बहवः विषयाः अत्र सन्ति। शीघ्रफलानयने तस्य छेदकादीनां निर्माणे निर्धारणे च समर्थः भविष्यति। अर्थात् शीघ्रफलानयने तत्र शीघ्रफलस्य प्रतिपादने छेदकस्य निर्माणं कथं भवति। छिद्यन्ते गोल विषयाः सर्वसंशया इति छेदकः, तर्हि तस्य निर्धारणेऽपि किं भवति, समर्थः भविष्यति। एवमेव ग्रहाणां स्फुटीकरणे यानि सोपानानि सन्ति तेषां विश्लेषणे ग्रन्थिभेदने च पटुः भविष्यति। अर्थात् ग्रहाणां स्पष्टीकरणे कीदृशानि सोपानानि भवन्ति, कानि च तानि इत्येषां तावत् विश्लेषणेऽपि नैपुण्यम् आगमिष्यति इति। अयि भो मित्राणि, करणस्य संसाधने बहूनि विषयानि सन्ति। बहवः विषयाः तत्र वर्तन्ते, बहूनि कारणानि अपि वर्तन्ते। कथं मन्दकरणस्य आनयनम् आचार्येण न कृतमिति, शीघ्रकरणस्य आनयनं कथं कृतं, मन्दकर्ण शीघ्रकरणयोः मध्ये किमन्तरं भजते। एतादृशाः बहवः विषयाः अत्र विचारणीयाः सन्ति। इदानीं भवतां समक्षं तावत् परिचयः अस्य उपस्थाप्यते। पश्यन्तु, यात्रा विवाहोत्सवजातकादौ खेटस्फुटैरेव फलस्फुटत्वं स्यात् प्रोच्यते तेन नभश्चराणां स्फुटक्रियादृग्गणितैक्यकृजा। एवं आचार्य भास्करोक्त वचनात् आदेश शास्त्रेऽस्मिन् स्पष्ट ग्रहानुरोधेनैव शुभाशुभ स्फुटफलानां ज्ञानं मुहूर्तादीनां निर्धारणं च भवति। अतएव अस्य सार्थकता सिद्धये सर्वेषु सिद्धान्त ग्रन्थेषु स्पष्टग्रहाणाम् आनयनं वर्णितम् अस्ति। तस्मिन्नेव क्रमे वेदविधिना ग्रहाणाम् एकभगणपूर्तिकालं विज्ञाय तावता दिवससमूहेन तावत् किं भवति, चक्रांशान् विभज्य ग्रहस्य एकदिनसम्बन्धिनी गतिः ज्ञायते। सा ग्रहाणां मध्यमा गतिः भवति। तया एव नियतया गत्या मध्यम ग्रहः क्रांतिवृत्ते भ्रमति इति कल्पितमस्ति। यस्मिन् कस्मिन् नियते दिने वेदेन स्पष्टग्रहाणां स्थितिर्ज्ञायते तान् मध्यमाग्रहान् परिकल्प्य कालान्तरे नुपाति न मध्यम ग्रह स्थितिर्ज्ञायते। वस्तुस्थिति किं भवति, सिद्धान्त ग्रन्थेषु कल्पादित एवादृशी कल्पना तावत् गणना वा प्रतिपादिता वर्तते। वस्तुतः करण ग्रन्थेषु यदि विचार्यते चेत् किं भवति, शक संवत्सरस्य कस्माश्चित् नियत दिनात् गणना क्रियते। कल्पारम्भः सृष्टि प्रवृत्ति कल्पनया सर्वेपि ग्रहाः कल्पारम्भे निरक्षदेशे सूर्योदय काले मेषादावासन्निति शास्त्रकारैः कल्प्यते। परञ्च
कल्पस्य कुदीन संख्यापि सिद्धांत ग्रंथेषु पठिता वर्तते। कल्पादि तो वर्तमान दिन पर्यंतम या दिन संख्या सा आहारगण पदवाच्यो भवतीति। अतः ग्रहाणां कल्पे भगण पूर्ति कालोपि सिद्धांत ग्रंथेषु पठिता वर्तते। ततः किमुक्तं तत्र यदि कल्पकुदीनैः कल्पग्रह भगणात् तर्हि आहारगणेन किमिति अनुपातेन ग्रहस्य भगणादिकं मानं ज्ञायते। तत्र किं भवति? तत्र भगणान् विहाय शेषं रास्यादिकं मध्यमो ग्रहो भवति। तस्य मध्यम ग्रहस्य केन्द्रं साध्यते चेत् किं भवति? मंदो चात् मध्यम ग्रहो विशोध्यते तदा तस्य मंद केन्द्रम् इति। शीघ्रोचात् विशोधते सति शीघ्र केन्द्रम्। ग्रहं तावत् ग्रहमानं तावत् मंदोचात् शीघ्रोचात् विशुद्धैव केन्द्र ज्ञानम् अस्माभिः कर्तुं शक्यते। एवं मंद केन्द्रवशात् भुजं संसाध्यते। पुनश्च भुजकोट्यानुरोधेन मंद फलस्य साधनं क्रियते। मंद फलान्तरं स्फुटकोटि संसाधनं कृत्वा भुज स्फुटकोट्यानुरोधेन कर्णानयनम् अत्र इदानीं प्रसंगे अभीष्टम् अस्ति। अर्थात शीघ्र कर्णस्य आनयनं कथं कर्तुं शक्यते इदमेव अद्यतनीय पठनीय पाठो वर्तते भवतां समक्षम्। वस्तुतः शीघ्र कर्णस्य साधनं कृत्वा शीघ्र फलानयनं विधाय स्फुटग्रहस्यानयनं भवति। सूर्यचन्द्रौ तु मन्दफलादेव स्फुटौ भवतः, परञ्च पंचताराग्रहा शीघ्र मंदफलयोः संस्कारेण संस्कृतो भूत्वा स्फुटतां यान्ति। अयं क्रमः स्फुटग्रहानयने गृह्यते। परञ्च शीघ्र करणं विना शीघ्र फलस्य कल्पना एव नैव भवितुमर्हति, नैव कर्तुं शक्यते। अतस्मादेव कारणात् शीघ्र करणानुरोधेन शीघ्र फलस्य साधनं क्रियते। तत्र किं नाम शीघ्र करणमिति? यदि अस्माभिः तत्र परिभाषा विशेषणं गृह्यते, अत्र परिभाषा बलात् किमपि विचार्यते चेत् किं भवति? भूकेन्द्रात् त्रिज्या मृतव्यासार्धेन ग्रहस्य कक्षां विलेख्य ततः शीघ्रोचाभिमुखीयन्तफलज्यां दत्त्वा ततकेन्द्रेण त्रिज्यामित व्यासार्धेन शीघ्र प्रतिबितं च निर्माय स्पष्टमिदं यत् भूस्थानात् शीघ्र प्रतिवृतस्थ ग्रहं यावत् कर्णः एव शीघ्र कर्णः भवति इति। यथा पश्यन्तु क्षेत्रेऽस्मिन् कथं दृश्यते तस्य स्वरूपं पश्यन्तु। शीघ्र प्रतिवृतस्य कल्पना कथं कृता वर्तते। कक्षावृतं च निर्धारितं वर्तते यत्र ग्रहाणाम् आनयनम् अस्माभिः कर्तुं शक्यते। अत्र पश्यन्तु चित्रेऽस्मिन् कीदृशं तावत् परिचयः वर्तते। भूपदेन भूकेन्द्रमिति, भूकेन्द्रात् अभीष्टत्रिज्या कृतं वृत्तं कक्षावृत्तं वर्तते। भूके अन्तफलज्या, भूकेन्द्रात् अन्तफलज्या तुल्यांतरात् के केन्द्रात् कृतं शीघ्र प्रतिवृत्तं भवति। अस्मिन्नेव वृत्ते वास्तविको ग्रहो भ्रमति। कक्षा शीघ्र प्रतिवृत्तयोः केन्द्रगता रेखा नीचोच रेखा प्रतिवृत्ते यत्र लगति तत्र ओ स्थले शीघ्रोचम स्थानम्। ग्रहपदेन तावत् प्रतिमंडले ग्रहस्थानम्। एवं किं भवति? भूकेन्द्रात् शीघ्र प्रतिवृतस्थ दृष्टिपलब्ध ग्रहो परिगतं शीघ्र करणसूत्रम् कक्षावृत्ते यत्र लगति तत्र स्थले स्पष्ट ग्रहो भवतीति। तत्र प्रतिवृतस्थ बिंदोर्नीचोच रेखा समानांतरा कक्षावृत्तीयतिर्यगर्योपरि जा लंब रेखा सा कक्षावृत्ते यत्र लगति तत्र मौ बिंदौ मंद स्पष्ट ग्रहो भवति। एतयोरेव कक्षावृत्तीययो मंद स्पष्ट ग्रहयो अंतरम मौस चाप तुल्यम शीघ्र फलम भवति। वस्तु स्थिति किं भवति? कि भू अर्थात ऊ तुल्यम नीनी तुल्यम ग्रौम तुल्यम एव स्यात् तस्य संज्ञा शीघ्रांत फलज्या कर्तुं शक्यते। शीघ्र प्रतिवृत्ति ऊ पदेन तावत् शीघ्रोच्चम इति गृहीतमस्ति। नी पदेन नी शीघ्र नीचम, शीघ्र नीचोच वृत्ते ऊ द्वयम ऊचम नीचम द्वयम इति नीच पदम तावत् परिभाषितं लिखितं वा वर्तते। भूग्र पदेन शीघ्र कर्णः एवं च कोटिज्यान्त फलज्योर्योगो
मकरादि केंद्रे कोटिः कोटिजयान्त फलजयोरन्तरं च करकादि केंद्रे भुजज्या भुजः भुजकोट्योर वर्गजोग पदम शीघ्र कर्णः अथवा शीघ्र नीचो च भंग्याम भूस्थानात् शीघ्र परिधिस्थ ग्रहं जावन् नीतं सूत्रम चल कर्णः भवति। तत्र मकरादि केंद्रे त्रिज्या कोटि फलयोर योगेन करकादि केंद्रे च त्रिज्या कोटि फलयोर अंतरेण कोटिः भुज फलम भुजः भुज कोट्योर वैगैक्य पदम शीघ्र कर्णः भवति। एवं तत्र प्रतिपादितं वर्तते तावत् परिचय रूपेण शीघ्र कर्णं किमिति, शीघ्र कर्णस्य प्रयोजनं कथमिति, शीघ्र कर्णं कथम् आनीयते, शीघ्र फलं कुत्र कुत्र प्राप्यते, तावत् ये केऽपि अस्माकं ग्रहाः वर्णिताः सन्ति तेषु कुत्र कुत्र शीघ्र कर्णस्य आनेनं पूर्वकं शीघ्र फलस्य संसाधनं वा कर्तुं शक्यते। तादृशानि बहूनि स्थलानि यत्र विराजन्ते। अयि भो मित्राणि, तत्र पाठेऽस्मिन् बहूनि पारिभाषिक पदानि वर्तन्ते। तत्र किं भवति, यथा शीघ्रोचम, वस्तुतः शीघ्रोचम शीघ्रनीचं शीघ्रकेन्द्रम् इदं मूलं वर्तते। कथमिति तत्तर्हि शीघ्रोचस्य यदि विचारः क्रियते चेत् किं भवति, वस्तुतः शीघ्र प्रतिवृत्ति इदं काल्पनिकं स्थानं वर्तते। यदा शीघ्रोचात् तावत् सर्वोच्च स्थाने गच्छति कः, ग्रहः भू अपेक्षया शीघ्रगतिकः भवति, तयैव शीघ्रोच संज्ञा इति क्रियते। एवमेव शीघ्रकेन्द्रम् इति तत्र किं भवति, तद् अंतर्ग्रहयोः उच्चं वास्तव ग्रह एव कल्पितोऽस्ति, तस्य गतिश्च मध्यम ग्रहस्य रवेरपेक्षया अधिका। यद्यपि बहिर्ग्रहाणां शीघ्रोचम रविरेव, तस्य गतिश्च बहिर्ग्रहाणाम् अपेक्षया अधिका भवति। अतो यदि शीघ्रोचम स्थिरं कल्प्यते तदा मध्यमो ग्रहः शीघ्रोचात् विरुद्ध दिशि भ्रमन् दृश्यते। एवं तत्र परिकल्पितं च वर्तते शीघ्र केन्द्रम्। कथं तत्र शीघ्रोचात् यदि मन्दस्पष्टग्रहः विशोध्यते तदा शीघ्र केन्द्रं भवति। यतोहि मन्दस्पष्टग्रहः शीघ्रोच दिशि स्पष्टो दृश्यते, यतः शीघ्र फलमपि मे शान्ति केन्द्रे धनं तुलादौ च ऋणं भवति। यदि शीघ्र परिधिवृत्तस्य परिकल्पना क्रियते चेत् किं भवति, मन्दस्पष्ट ग्रहयोः परमन्तरं शीघ्र फलसंज्ञकं भवति। तस्य ज्या शीघ्रान्त फलज्या शब्देव न व्यवह्रियते। तत्र किं भवति, शीघ्रान्त फलज्या व्यासार्धेन कृतं व्रतं शीघ्र परिधि संज्ञकं भवति। सिद्धान्त ग्रन्थेषु इमः वेदोपलब्धाः पठिताः सन्ति। यदि वृत्तचित्र से चर्चा क्रियते पश्यन्तु भवतां समक्षं दृश्यते तावत् उच्चं कथं वर्तते, नीचं कथं वर्तते, ग्रहस्य स्थानं कुत्र प्रकल्पितं वर्तते, कर्णस्य आनेनं स्पष्टतया भवतां समक्षं दृश्यते। भू के प्र आदिपदेन भुजः कर्णः कोटिश्च भवतां समक्षं मया उपस्थापितमस्यन्ति पश्यन्तु। अयि भो मित्राणि, यदि पाठस्यास्य मूलश्लोकः तावत् विचार्यते चेत् किं भवति, पश्यन्तु, स्वकोटि जीवान्त फलज्जयोर्जो योगो मृगादावथ कर्ण कर्कटादौ केन्द्रेन्तरं तद्भुज जीवयोर्जद तद्वर्गैक्य मूलं कथितं स कर्णः त्रिज्या तथा कोटिफलेन युक्ता हीनं च तद्दुः फलवर्गयोगात् मूलं श्रुतिर्वान्त फलत्रिमौर्भ्यो वर्गैक्य राशिश्च तथा युतोनात् त्रिभज्जया कोटिफलाद् विनिघ्न्या कोटिज्जया वान्त फलाद् विनिघ्न्या मूलं श्रुतिर्वा मृदुदुः फलस्य चापं बुधा मंद फलं वदन्ति। एवं अस्माकं शास्त्रे प्रतिपादितं वर्तते। तत्र कथम एतस्य आनेनं, कथम केन्द्रवशात् एतस्य आनेनं कर्तुं शक्यते। अयि भो मित्राणि, यदि एतस्य व्याख्यानं क्रियते, सरलार्थः वा गृह्यते, पश्यन्तु किं भवति, मकरादौ केन्द्रे कोटिज्जया अन्तफलज्जयोर्योगः कर्कादौ तु यदन्तरं तस्य भुजज्जायाश्च वार्गैक्यपदं कर्णः भवति। तथा मृगादि केन्द्रे त्रिज्या कोटिफलयोर्योगः कर्क्यादौ तु यदन्तरं तस्य
भुजफलस्य च वर्गयोः योगपदं वा कर्णः भवति। तथा मृगादि केन्द्रे त्रिज्यान्त फलज्योर्वर्गयोगात् त्रिज्यया कोटिगुण्या द्विगुण्या च द्युतादथवा कोटिज्यया अंत फलज्यया गुण्या द्विगुण्या च द्युतात् करकादौ तु हीनात् मूलं वा श्रुतिः स्यात्। अतः परं यद् भुज फलस्य चापं भवति तद्ग्रहस्य तदेव मानं तस्य ग्रहस्य मंदफल संज्ञकं भवति। अय्यो मित्राणि, यदि भवतां समक्षम् अस्य उपपत्तिः विचार्यते, कथं फलस्य उत्पत्तिर्तावत् भवति इति, कथं फलम् आगतं, कथं च एतादृशी गणितक्रिया प्रतिपादिता वर्तते, तस्य मूलत्वं किमिति च तर्हि किं भवति। समायां भूमौ बिन्दुं कृत्वा तां भूमिं प्रकल्प्य ततः त्रिज्यामितेन कर्कटेन कक्षामण्डलं लिखेत्। तद्भगणाङ्कृतं कृत्वा मेषादे आरभ्य ग्रहम् उच्चं च दत्त्वा तत्र चिह्ने कार्ये ततो भू बिन्दु उच्च चिह्नयो उपरि दीर्घा रेखा कार्या सा च किं भवति, उच्च संज्ञिका भवति। अथ च तदुत्पन्न चापेन कक्षामण्डले अन्या तिर्यग् रेखा च कार्या तत्र भू बिंदौ रूप या अंत फलज्या ऊचोन्मुखीं दत्त्वा तदग्रे त्रिज्या मित कर्कटेन प्रतिमंडलं च कार्यम्। तत्र किं भवति, उच्च रेखाया सह यत्र संपातः स प्रतिमंडले ऊच संज्ञकं गेयम्। तस्माद् ऊच भोगं विलोमं दत्त्वा तत्र प्रतिमंडले मेषादिर्गेयः। ततो ग्रह अनुलोमं दत्त्वा तत्र चिह्नं कार्यम्। अतः परं प्रतिमंडल मध्ये अपि अन्यथा तिर्यग् रेखा कार्या। तिर्यग् रेखयोर अंत फलज्या तुल्यमेव सर्वत्र भवति। अतः ग्रहोच रेखयोः अंतरं भुजज्यया संज्ञिका, ग्रह तावत् तिर्यग् रेखयोर अंतरं कोटिज्यया संज्ञिका। प्रतिमंडलस्थ ग्रहाद् भू बिंदुगामी सूत्रम कर्णः। कर्ण सूत्रस्य कक्षावृत्तस्य च यत्र संपातः तत्र स्पष्ट ग्रहो भवति। कक्षामण्डले स्फुट मध्यमयोः अंतरं तावत् फलं भवति। तच्च मध्यम ग्रहात् स्फुटे अग्रस्थे धनं पृष्ठस्थे च ऋणमिति किल तत्र ग्रह संस्थानम्। कक्षावृत्त प्रतिवृत्तीय तिर्यगस्थ रेखयोरन्तरम् अंतफलज्यया भवति। प्रतिमंडले कोटिज्या अंतफलज्यया ग्रादुपरि भवति। अतः किं भवति तावत् मृगादि केन्द्रे तत्र तदैक्यं स्फुटो कोटिः, कर्कादौ तु तदधो अतः तत्रदनन्तरं स्फुटा कोटिः स्यात्। स्फुट कोटि मूलस्य भू बिन्दोश्च तदन्तरं तद्भुजज्या तुल्यमेव स्यात्। अतः तयोः भुजकोटयोर्वर्ग योगात् पदं कर्णोपपन्नम्। अत्र यदि कोटिज्या अंतफलज्योर्योगस्यान्तरस्य च वर्गः कार्यः स एव तत्र किं कथं भवति, स च एवं भवति। पश्यन्तु, खण्डद्वयस्याभिहतिर्द्विनिर्णी तत्खण्डवर्गैक्ययुताकृतिः वा अनेन प्रकारेण भास्करेण तावत् कृति संसाधनं प्रतिपादितं। तत्र कोटिज्या एकं खण्डम् अंतफलज्या द्वितीयं खण्डम् आभ्यां वर्गः कृतं। तावत् को अं पद्वयं को एक व अं व एक अनेन प्रकारेण इयं अस्य योगस्य तावत् इय योगस्य वर्तते अंतरं को अनेन प्रकारेण इदानीं भुजज्या वशादपि वर्गः संसाधितं वर्तते। कोटिज्या वर्गो न त्रिज्या वर्गो भुजज्या वर्गः स्यादिति जातो भुजज्या वर्गः। एवमत्र भवतां समक्षम् एतस्य स्वरूपं दृश्यते। अनयोर्यावज्योगः क्रियते तावत् धनर्णयोः कोटिज्या वर्गयोस्तुल्यत्वनास्य कृते त्रिज्या अंतफलज्योर्वर्गैक्य कोटिं त्यजफलज्या गुणिया द्विनिघ्नया च युतं जातम्। एवं मृगादि केन्द्रे कर्कादि केन्द्रे तु तया हीनं भवति। एवं तन्मूलं कर्णः इति उपपद्यते। क्षेत्रेण तावत् स्पष्टीकरणं मया क्रियते। पश्यन्तु कथम् अत्र चित्रेषु पश्यन्तु, क इति तावत् केन्द्रं भवति,
एवमेव अत्र अंतरम भवतां समक्षम दृश्यते कथम च किं किं च विभाजितं वर्तते। भवतां समक्षम इदं चित्रं मया उपस्थापितम् अस्ति। पश्यन्तु कथं तावत् मंदकर्णस्य आनेने भुज कोट्योः प्रभावो भवति इति, अथवा ग्रहस्य यद् स्थानं वर्तते स तु अस्माभिः भूमौ स्थितजनैः तावत् दृष्टिसूत्रात्मके एव स्वयमेव दृश्यते। एकस्मिन् दृष्टिसूत्रे सग्रह आयाति, यद्यपि तस्य मान आनयनार्थम् ऊंचात् विशुद्ध तावत् केन्द्रादिवशात् फलान्तरवशात् वा संस्कार विशेषेण भुजकोटिकर्णयोः ज्ञानपुरस्सरमेव तस्य मानस्य संसाधनम् अस्माभिः कर्तुं शक्यते। अतोऽत्र चित्रेऽस्मिन् सर्वमपि परिनिष्ठितं वर्तते। यदि अग्रे विचार्यते तस्य तावत् परिचयः पश्यन्तु, अत्र किं भवति? प्रतिवृत्ति ग्रहः इति ग्रहपदवाच्यो भवति। कक्षावृत्ति मध्यम ग्रह म इति पदेन कोगो अर्थात् अंतफलज्जया तुल्यम एव ज्या अभवति, तत्र सदतुल्यम मग्रतुल्यम एव भवति। प्रतिवृत्ति उच्चस्थानम उ पदेन तावत् व्यवहृतं वर्तते। यद्यपि कक्षावृत्ति उच्चस्थानम उ विशेष रूपेण चिह्नांकितं वर्तते। केंद्रम उग्र वर्तते, केंद्र ज्या कोश अर्थात ज्या की तुल्यमेव भवति। एवमेव केंद्र कोटि ज्या मस तुल्यम कोज्या के तुल्यमेव भवति। स्पष्टा कोटि यत्र ग्रस तुल्यम मस धन मग्र तुल्यमेव भवति, यस्य अनेनं कोज्या के अर्थात ज्या अतुल्यम मकरादि केंद्रे सति भवति। यदि करकादि केंद्रं स्यात् तर्हि किं कर्तव्यम्? तर्हि विचार्यते यत् किं भवति, समग्र अर्थात मसतः यदि मग्र ऋणं क्रियते तर्हि तस्य स्वरूपं समग्र भवति। अर्थात कोज्या के ऋणं क्रियते ज्या अत्र को ग्र स जात त्रिभुजे को ग्र द्वयम् एवं अर्थात को स द्वयं धनं को स द्वयम् इति मिलित्वा को ग्र द्वयं भवति। अत्रानुपातः गणितीयः कृतः वर्तते। पश्यन्तु तावत् तत्र भुज कोटिभ्यां तावत् कथं कर्णस्य संसाधनं कृतं वर्तते तथा अग्रे पश्यन्तु। अत्र किं भवति वा तत्र कस्य कद्वयं यद् वर्तते कस्य वर्गः यः वर्तते तदा किं स्प को वर्ग तावत् ज्या को वर्गं संयुज्य तस्य मूलत्वं यद् गृहीतं वर्तते भवतां समक्षं दृश्यते। को अर्थात कर्णपदेन किमिति स्प को वर्ग जो धनम ऋणम ज्या को वर्गेन तो पुनः वर्गमूलं च गृह्यते चेत् तस्य स्वरूपं कतुल्यमेव भवति। एवमेव तावत् कोज्या वर्गात् के धनम ऋणम द्वितीय द्विगुणित कोज्या के ज्या अ धनम ज्या वर्ग अ धनम ज्या कोटि ज्या अनुपातेन तावत् समीकरणयोर् मूलेन कर्णमानं भवति। अनेन प्रकारेण यदि अग्रे विचार्यते चेत् पश्यन्तु तावत् स्वरूपं कथम् आनीतम् अस्ति। को अर्थात् कर्णं कथम् इति त्रिज्या वर्ग धनं ज्या वर्गस्य अ धन ऋण द्विगुणित कोज्या के ज्या अ इत्युत्पद्यते तावत् कर्णस्य आनयनम्। अयि भो मित्राणि, कर्णस्य संसाधनम् अतीव सारल्येन आचार्य भास्करेण प्रतिपादितमस्ति। वस्तुतः अत्र न दृष्टं, परञ्च तैः गोलाध्याये एकः प्रश्नः समुपस्थापितः यत् कथं शीघ्र कर्णस्य आनयनं यथाचार्येण कृतं तथा मन्दकर्णस्य आनयनं न कृतं। यद्यपि तत्रापि भुजकोटि आगच्छति, तत्रापि अंतरं भवति, परञ्च तैः तथा गोलाध्याये यत् किमपि निदर्शनमस्ति तत्र वर्तते यत् अत्यल्पकारणत्वात् अत्यल्पसी एव भागग्रहणात् तस्य अंतरं न किमपि भवति। अतोऽस्मादेव कारणात् मन्दकर्णे तावत् मन्दफल संसाधने मन्दकर्णं विनैव तावत् तत् सर्वमपि संसाधितं वर्तते। यद्यपि शीघ्रफले तथा न भवति, यतोहि शीघ्रफलात्मकं मानमपि बृहद् बृहद् भवति। शीघ्रफलं शीघ्रकक्षा तावत् पश्यन्तु तावत् शीघ्रपरिधि मानं वर्तते सा अतीव बृहत् परिमाणात्मकं वर्तते अपेक्षया मंद परिधि। यद्यपि शीघ्र परिधेः तावत् प्रचालनं तावत् संविचार्य आचार्येण उक्तं यत् अत्र भुजकोटिभ्यां कर्णज्ञानम् अवश्यमेव करणीयम्। यतोहि यदि कर्णज्ञानं न क्रियते चेत्
तद्वसात् स्फुटग्रहस्य संसाधनम् अस्माभिः न कदापि कर्तुं शक्यते। अतस्मादेव कारणात् आचार्येण तावत् शीघ्रफलस्य संसाधने शीघ्रकरणस्य महत्वपूर्णं स्थानं दत्तम् इति। यद्यपि मंदकरणे मंदफल संसाधने मंदकरणस्य तथा विधं स्थानं न दत्तं, यद्यपि तस्य चर्चा कृता, परञ्च फल प्रतिपादने शीघ्रकरणस्यैव तावत् आनयनं कृत्वा तदपश्चात् स्फुटग्रहणं संसाधनं विहितम् अत्र। अयि भो मित्राणि, यदि पाठस्यास्य सारांशिका विचार्यते, कश्च तावत् सारः सारभूतः किमिति, तर्हि किं भवति? वस्तुतः शीघ्रोचम शीघ्र कक्षावृते शीघ्र प्रतिवृते वा काल्पनिकं स्थानं भवति। यद्यपि न आकाशस्य कस्मिंश्चित् अपि भागविशेषे शीघ्रोचस्य संदर्शनम् अस्माभिः न कर्तुं शक्यते। यथा ग्रहः भवति तथा शीघ्रोचम न भवति। इदं काल्पनिकं स्थानं वर्तते। आचार्य भास्करेण इदम् उक्तम् अपि कल्पनीयं तावत् बहुशः अतुस्मादेव कारणात् निष्पद्यते यत् वस्तुतः शीघ्रोचम मंदोचम इदं काल्पनिकं स्थानं वर्तते। तद्वशात् ग्रहणं स्फटिकरणे तावत् सारल्यम् अनुभूयते, तावत् सरलता भवति, तावच्च तावत् सौविध्यं भवति। तस्मादेव कारणात् एतस्य संग्रहोऽपि यत्र कृतम् इति। वस्तुतः मन्दस्फुटौ रविचन्द्रौ भूकेन्द्रिकक्षयोर्भ्रमतः, अतः मन्दस्पष्टाविवतौ स्पष्टौ भवतः कौ रविचन्द्रौ। परञ्च जे अन्ये ग्रहाः से सूर्याभिप्रायिक कक्षासु भ्रमन्ति, अतः तेषु शीघ्रफलस्यापि संस्कारः क्रियते। भूकेन्द्रात् ग्रहं यावत् काल्पनिकं सूत्रं कर्णरूपसंज्ञकं भवति। इदमेव शीघ्र प्रतिवृतस्थे ग्रहे गते सति शीघ्रकरणसंज्ञको भवति। तद्वशादेव ग्रहाणां स्फुटत्वं स्फुटरूपेण परिदर्शनं दृग्गोचरगतं ग्रह तावत् संसाधनम् अस्माभिः कर्तुं शक्यते। केन? शीघ्रकरणेनैव। वस्तुतः मंदफले मंदकरणस्य प्रयोगः स्वल्पान्तरात् न क्रियते। पूर्वमेव मया उक्तम्। इदं महत्वपूर्णं तथ्यं वर्तते यत् स्वल्पान्तरात् भूते सति मंदकरणस्य आनयनम् आचार्येण न कृतम् इति। परञ्च करणसाधनात् पूर्वं स्फुटाकोटिसाधनं निश्चयेन क्रियते, करणीयमपि। यतोहि यदि स्फुटाकोटिस्माभिः न संसाध्यते चेत् तद्वशात् करणस्य संसाधनं सम्यक्तया न कर्तुं शक्यते। अतस्मादेव कारणात् कर्ण संसाधन प्रसंगे स्फुटकोट्याः संसाधनम् अवश्यमेव करणीयम्। अतः पाठेऽस्मिन् तावत् सारल्येन तावत् कर्ण संसाधन विधि प्रतिपादिता वर्तते। भवद्भिः अवश्यमेव तावत् एतस्य अध्ययनं करणीयं यत् कर्णस्य संसाधनं सिद्धान्त शिरोमणौ आचार्य भास्करेण केन प्रकारेण तत्र कृतं वर्तते, तथा च गणित क्रियायाम् एतस्य उपयोगः कथं भवति इति एतत् सर्वम् अपि सुविचार्य भवद्भिः तावत् तस्य अध्ययनम् अवश्यमेव करणीयम्। अत्रैव मया विरम्यते। जयतु भारतम्, जयतु संस्कृतम्।